गोभाजयत्यया सथयत् सर्वथ पूरुषम् यदहं वाजयन्निमा ओषधीरुहस्त आदधे आत्मा यक्ष्मस्य नश्यति पुराजीवगृभो यथा यदोषधयः सङ्गच्छन्ते राजानः समितामिव विप्रः स उच्यते भिषग्रक्षोहामीव जातनः निष्कृतिर्नाम वो माताथा यो यज्ञस्थसङ्कृतिः सराः पतत्रिणीस्तनयदामयति निष्कृता अन्यावो अन्यामवत्वन्यान्यस्या उपावता ताः सर्वा ओषधयः संविधाना इदं मे प्रावतावजः उच्छुष्मा ओषधीनां गावो गोष्ठादिवेरते धनमोदनिष्यन्दीनामात्मानन्दमपूरुष अधिविश्वाः परिष्ठास्तेन इव व्रजमक्रमुः ओषधयः प्राजुच्य भुर्यत्किञ्चिदनुवागोरवः यास्त आतस्थुरात्मानय्यामि विशुः परुः परुः तास्ते यक्ष्मं विबाधन्तामुग्रो मध्यमशीरिव साकं प्रपदश्येनेन गिगिधीविना साकं वादस्य ध्राज्या साकर्णस्य विहागया अश्वावतीमो सोमवतीमोर्जयन्ती मुदोजसम् आवित्सि सर्वा ओषधीरस्मा अरिष्टदादये याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्जन्पगोहसः या ओषधयः सोमराज्ञी प्रविष्टाः पृथिवीमनो तासान् त्वमस्युत्तमा प्रणो जीवातवे सुवा अपपतन्तीरवदन्ति व ओषधयः परि यञ्जीवमश्नवामहै न सरिष्याधिपूरुषः याश्चेदमुपशृण्वन्ति याश्च दूरं परागताः इह सङ्गत्यताः सर्वा अस्मै सन्दत्तभेषजम् मावो निषत्खलिता यस्मै चाहङ्खनामि वः विपच्य दुष्पदस्माकगो सर्वमस्मनादुरम् ओषधयः संवदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तगोराजं तारयामसि ಆಡರು